हरिः ओम् गणानां गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिर्सीदसादनम् ॐ श्री महागणपतये नमः। आयुरारोग्य ऐश्वर्यं श्रियं पुष्टिं च वर्धया बालो भास्कर वाक्ताण्डा चण्डरस्मिदिवाकर आयुरारोग्य ऐश्वर्यं श्रियं पुष्टिं च वर्धया बालो भास्कर वाक्ताण्डा चण्डरस्मिदिवाकर आयुरारोग्य ऐश्वर्यं श्रियं पुष्टिं च वर्धया बालो भास्कर वाक्ताण्डा चण्डरस्मिदिवाकर आयुरारोग्य ऐश्वर्यं श्रियं पुष्टिं च वर्धया। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो ऋषभे नमः नमस्ते अस्तधन्वने बाहुभ्यापतते नमः या देशशिवतमा शिवं बभूवते नमः शिवादरव्यायातपतया नो रुद्रपटया या ते रुद्रशिवादनो घोरापापकाशिनी तया नस्तनुवासन्तमया गिरिसन्तापिशाकसी या विधिङ्कृतस्ते विवश्यस्तमे शिवाङ्गिरित्ततां गुरुवाहिकं शेत्पुरुषं जगते शिवेन वचसा त्वागिरिशाच्छावदामसि यथा नः सर्वमिज्जगयक्ष्मकं समनासते अद्यवोदयका प्रथमोदेभ्योऽभिषके अनेके सदर्भाञ्जम्भयन् सर्वादियाधान्यः असव्यस्ताम्रो अर्कमुपश्यमङ्गलः ये देवागं रुद्राभितो दीक्षस्तुता सहस्रतो वैशाखं येन इमहे असव्यो सत्पतिरीलग्रीवो विलोकितः उदैनं गोपालसन्नसन्नदहार्यः उदैनं विश्वाभूतसृष्टोपणयादिनः नमोऽस्तुलीलग्रीवाय साक्षाय मीदृशे अथो ये सुतत्वानोहन्ते नमः प्रपञ्चधर्मणस्तभयो रात्रियोज्याम् अनेकन्नर्तेषु आवरस्य कङ्कते या ते हेतर्मे दृष्टमस्ते बभूवते तयास्मान् नमस्ते अस्त्वायुधाय उपाभ्यासे वो बाहुभ्यां धर्मणे परिधे धर्मणो हेतिरस्मान् विरक्त विश्वतः अतो ये सुदस्तायस्पन्निते हितम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो ऋषभे नमः नमस्ते अस्तुधन्वने बाहुभ्यामुदते नमः या देशस्मदमा शिवं बभूवते तनः शिवादरव्यायातपतया नो युद्धवलया या ते रुद्रेवादनो घोरापापकार्तिनी या नस्तदासन्तमया गिरिसन्तापिशाकसी नामसिंहाक्षविवस्वस्तमे शिवाङ्गिरित्ततां शेत्पुरुषं जगते शिवेन वजदात्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगयक्ष्मकं समनासते अद्यवोदयक्ता प्रथमोदेभ्योऽभिषके अनेकस्तदर्भाञ्जम्भयन् सर्वादियातधान्यः असव्यस्ताम्रो अर्कमुपश्यमङ्गलः ये देवागरुद्राभितो दीक्षस्तुता सहस्रो वैशाखं येन इमहे असव्यो सत्पतिरीलग्रीवो विलोकितः उदैनं गोपालसन्नसन्नदहार्यः उदैनं विश्वाभूतसृष्टोपणयादिनः नमोऽस्तु नीलग्रीवाय साक्षाय मीदृशे अतो ये सत्त्वानों तेभ्यः नमः प्रपञ्चधन्वनस्तभयो रात्रियोज्याम् यास्ते सर्पराधा भगवो अवदत्त धरस्तकं सहस्राक्षिधे सुते निशीलकल्याणामुखा शिवो नः शिवना भव वेद्यन्तरकपद्यनवसल्यो बाणवागुम्बुता अनेसन्दस्येतु आवृत्सते या ते हेतुर्मे दृष्टमस्ते बभूवते तनः तयास्मान् दृश्यस्वक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानादधाजिष्टवे उभाभ्यापते नमो बाहुभ्यां तवधन्वने परिते धर्मणो हेतिरस्मान् विरक्त विश्वतः अतो विश्वभार्यात्पुण्यते हितम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो ऋषभे नमः नमस्ते अस्तुधन्वने बाहुभ्यामुदते नमः या देशशिवतमा शिवं बभूवते तनः शिवादरव्यायातपतया नो रुद्रपटया या ते रुद्रशिवातनो घोरापापकाशिनी तया नस्तनुवासन्तमया गिरिसन्तापिशाकसी या विधिङ्कृतस्ते विवस्वस्तमे शिवाङ्गिरित्ततां गुरुमानिकं शेत्पुरुषं जगते शिवेन वददात्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगयक्ष्मकं समनासते
अद्योदरक्ता प्रथमो दैव्योऽभिषके अहेगिष्टदर्भाज्यम्बयं सर्वाश्रयातु धान्यः असौ यस्ताम्रो अर्धगुब्रश्मङ्गलः ये हेमागुं रुद्राभितो दिक्षश्रुता सहस्रो वैशाखुं येडयीमहे असव्यो वसुत्पतिलीलग्रीवो विलोहितः उतेनं गोपालचन्द्रदन्ददहार्यः उतेनं विश्वाभूतदृष्टोपडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे रथो ये सुदुत्वाणहं तेभ्यो कर्णमः ब्रह्मजन्मनस्तोभयो रात्रियोध्यां याश्रयसपराधा भगवोपा भवदत्तजलसं सहस्राक्षसेसुते निशीलजल्याणामुखा शिवो न श्रवणा भव विद्यन्तरक्तपद्दिनं शल्यो भाणवाकुम्भुता अनेसन्नस्तेषु वापुरस्य शङ्किते याते हेतिर्मे दट्टमस्ते बभूव तेतुः तयास्मान् विश्वस्वश्रिया परिभुजा नमस्ते अस्त्वायुधायाना तदाधिष्टवे उभाभ्यामुते नमो बाहुभ्यां तव धन्मने परिते धन्मनो हेतिरस्मान् विनक्त विश्वतः अतो ईश्वरायस्मृते हितम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवहुतो ऋषभे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुदते नमः या देशश्वतमा शिवं बभूव तेतुः शिवादरव्यायातपदयानो रुद्रपडया यादे रुद्रशिवातनो रघोरापापकाशिनी तया नस्तनुवाशन्तमयागिरिदन्ताभिषाकशीः याविसिङ्गृतसेवत्सस्तवे शिवाङ्गिरित्वतां परमाणिकं शेत्पुरुषं जगते शिवेन वजदात्वागिरिजाच्छामदापसि यथा नः सर्वविद्यगयक्ष्मं सुमनासते अद्यवोदरक्ता प्रथमो दैव्योऽभिषके अहीकिस्तुदर्भाञ्जम्बयं सर्भाजयातु धान्यः असौ यस्ताम्रोरमश्वस्वभुवनः ये चेमागुं रुद्राभितो दिक्षश्रुता सहस्रजो वैशाखुं येडयीमहे असव्यो वसत्पतिलीलग्रीवो विलोहितः उतेनं गोपालचन्द्रसंवृतहार्यः उतेनं विश्वाभूतान्तरिष्टोपडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे अतो ये तत्त्वानहं तेभ्यो वर्णमः प्रपञ्चधर्मनस्तमयो रात्रियोध्यां यास्तुते सर्पराधा भगवोप नवदत्तधरस्वं सहस्राक्षसेसुते निशीलजल्याणामुखा शिवो न श्रवणा भव विद्यन्तरक्तपद्दिनवशल्यो बाणवाकुम्भुताम् अनेकं नस्येषु आपुरस्य शङ्किते याते हेतन्मे दृष्टमस्ते बभूव तेतुः तयास्मान् विश्वस्वया परिभुजा नमस्ते अस्वायुधायानादताधिष्टवे उभाभ्यामुते नमो बाहुभ्यां तव धन्मने परिते धन्मनो हेतिरस्मान्मनक्त विश्रुतः अतो ईश्वरायस्मृते हितम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवहुतो ऋषभे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुदते नमः यातेषु शिवतमा शिवं बभूव तेतुः शिवादरव्यायातपदयानो रुद्रपडया याते रुद्रशिवातनो रघोरापापकाशिनी तया नस्तनुवासन्तमयागिरिदन्ताभिषाकशीः यामिसिङ्गतस्तेवत्सस्तवे शिवाङ्गिरित्तताङ्गुरमाहिकं शेत्पुरुषं जगते शिवेन वजदात्वागिरिशाच्छापदामसि यथा नः सर्वविद्यगयक्ष्मं सुमनासते अद्यवोचरक्ता प्रथमो दैव्योऽभिषके अहीकिस्तुदर्भाञ्जम्बयं सर्भाजयातु धान्यः असौ यस्ताम्रो अर्धगुब्रश्मङ्गलः ये चेमागुं रुद्राभितो दिक्षश्रुता सहस्रो वैशाखुं येडयीमहे असव्यो वसत्पतिलीलग्रीवो विलोहितः उतेनं गोपालचन्द्रसंवृतहार्यः उतेनं विश्वाभूतान्तरिष्टोपडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे अतो ये सत्त्वानहं तेभ्यो कर्णमः प्रपञ्चधन्मनस्तमयो रात्रियोध्यां याश्रयसपराधा भगवोप नवदत्तधरस्वं सहस्राक्षसेसुते निशीलजल्याणामुखा शिवो न श्रवणा भव वेद्यन्तरक्तपद्दिनवशल्यो भाणवाकुम्भुता अनेसन्नस्तेषु आपुरस्य शङ्किते याते हेतन्मे दृष्टमस्ते बभूव तेतुः तयास्मान् विश्वस्वया परिभुजा नमस्ते अस्त्वायुधायानादताधिष्टवे उभाभ्यामुते नमो बाहुभ्यां तव धन्मने परिते धन्मनो हेतिरस्मान् विनक्त विश्वतः अतो ईश्वरायस्मृते हितम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवहुतो ऋषभे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुदते नमः या देशश्वतमा शिवं बभूव तेतुः शिवादरव्यायातपदयानो रुद्रमडया याते रुद्रशिवातनो रघोरापापकाशिनी तया नस्तनुवासन्तमयागिरिदन्ताभिषाकशीः याविसिङ्गृतस्तेवत्सस्तवे शिवाङ्गिरित्तताङ्गुरमाहिकं शेत्पुरुषं जगते शिवेन वजदात्वागिरिशाच्छापदामसि यथा नः सर्वविद्यगयक्ष्मं सुमनासते अद्यवोचरक्ता प्रथमो दैव्योऽभिषके नहीकिस्तुदर्भाञ्जम्बयं सर्भाः
सर्वपरातयात् धान्यः असव्यस्ताम्रो अर्वपश्यमण्डलः ये चेमागं रुद्राविदो दिक्षसुधा सहस्रशो वैशाखं येडयिमहे असव्यो वसत्पतिनीलग्रे गोविलोहितः उदैनं गोपादसंगतः उदैनं विश्वाभूतादृष्टोमणयातरः नमोऽस्तुनीलग्रीवासः साक्षाय विदुषे अतो ये असुतत्पाणोऽहं तेभ्यो नमः प्रमञ्च धन्वनस्तो भयोरात्रियोज्यां यासदे सर्पराधा भगवो भव अवदत्य सरस्तकं सहस्राक्षते निषेधजल्यानामुका शिवो न श्रवणा भव विद्धन्दनकबद्धिनांशयो बाणवागुम्बुता अनेदन्नस्य स्वापरस्य चङ्गिते याते हेतुर्मे दृष्टमस्ते बहुवते दुरः तयास्मान् दीक्षाश्वश्वया परिभुजां नमस्ते अस्माभिधायानादधादिष्टवे उभाभ्यापदे नमो बाहुभ्यां तवधर्मणे परिचेदन्मनो हेतिरस्मान् विश्वतः अतो वैश्वारे स्मृतिदेहितम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यगौतोषवे नमः नमस्ते अस्तुधन्मने बाहुभ्यां तदे नमः या देशश्वतमः शिवं बभूवते तनः शिवादरव्यायातवतयां नो रुद्रमणया या ते रुद्रशिवातनो रघोरापापकाशिनी तया नः सर्वादन्तमया गिरिदन्ताभिषाकशीः या विदङ्गितस्तेन वत्सस्तमे शिवाङ्गिरित्तदां गर्भाहिं शेत्पुरुषं जगते शिवेन वचदा पागिरिशाख्यावदामसि यदा नः सर्वमिज्जगयक्ष्मं सुमनासते अद्य वोचदत्ता प्रसोदेभ्योऽभिषगे कलीकृष्णदर्वाञ्जम्भयं सर्वाजयातु धान्यः असव्यस्ताम्रो अनुरोधवर्षमङ्गलः ये चेमागं रुद्राविदो दृष्टसुधा सहस्रो वैशाखं येडयिमहे असभ्यो सत्पतिनीलग्रीवो विलोहितः उदैनं गोपादसन्मदसन्मुदहार्यः उदैनं विश्वाभूतादरिष्टोपणयादरः नमोऽस्तु नीलग्रीवासः साक्षाय मीनुषे अथो ये अस्य सत्त्वानहं तेभ्यो नमः प्रपञ्च धन्वनस्वभयोरात्रियोज्यां यास्य सर्पराधा भगवो वा अवदत्त सरस्वतं सहस्राक्षते निषेधजल्यानामुका शिवो न श्रवणा भव वेद्यन्तरकबद्धिमांसयो बाणवागुम्बुता अनेदं नस्येतु आपरस्य शङ्कितिः या ते हेतिर्मे दृष्टमस्ते बभूवते तनः तयास्मान् विश्वस्वष्टया परिभुजा नमस्ते अस्माभिधायानादधाधिष्टवे उभाभ्यां ते नमो बाहुभ्यां तव तन्मने परिचेदन्मनो हेतिरस्मान् विश्वतः अतो यैषदिस्तवाय स्मृतिदेहितम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतोषवे नमः नमस्ते अस्तुधन्मने बाहुभ्यां तदे नमः या देशशिवतमा शिवं बभूवते तनः शिवादरभ्यायातवतया नो रुद्रमणया या ते रुद्रशिवातनो रघोरापापकाशिनी तया नस्तनुवासन्तमया गिरिसन्ताभिषाकशीः यावदिङ्गितस्तेव स्वस्तमे शिवाङ्गिरित्ततां गुरुमाभिगं शेत्पुरुषं जगते शिवेर्वचितात्मागिरिजाच्छावदापसि यथा नः सर्वविज्जगयत्वं सुमनासते अद्यवोचदत्ता प्रथमोदेभ्योऽभिषगे मयीयस्य सर्वान् जम्बयन् सर्वादयातु धान्यः असव्यस्ताम्रो वरुणोर्वश्यमङ्गलः ये चेमागं रुद्राभितो दिक्षसुधा सहस्रो वैशाखं येडयिमहे असभ्यो वसत्पतिनीलग्रीवो विलोहितः उदैनं गोपादसंगतहार्यः उदैनं विश्वाभूतादृष्टोपणयातनः नमोऽस्तु नीलग्रीवासः साक्षाय मीनुषे नाथो ये अस्य सत्त्वानोऽहं तेभ्यो नमः प्रमुच्च धन्वनस्तोपयोरात्रियोज्यां यास्ति तत्पराधा भगवो भव अवदत्त सहस्राक्षते निषेधजल्यानामुका शिवो न श्रवणा भव विद्धन्दनकबद्धिमांसयो बाणवागुम्बुता अनेदन्नस्य स्वापरस्य शङ्किते या ते हेतिर्मे दृष्टमस्ते बभूवते तनः तयास्मान् विश्वस्वमेक्षया परिभुजा नमस्ते अस्माभिधायानादधाधिष्टवे उभाभ्यां ते नमो बाहुभ्यां तव तन्मने परिचेदन्मनो हेतिरस्मान् विश्वतः अतो वैश्वारे स्मृतिदेहितम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यगौतो ऋषवे नमः नमस्ते अस्तुधन्मने बाहुभ्यां तदे नमः या देशशिवतमा शिवं बभूवते तनः शिवादरव्यायातवतया नो रुद्रमणया या ते रुद्रशिवातनो रघोरापापकाशिनी तया नस्तनुवासन्तमया गिरिसन्ताभिषाकशीः यामसिंगिरधस्तेव वस्तस्तवे शिवाङ्गिरित्ततां गुरुमाहिं शेत्पुरुषं जगते शिवेर्वचदात्मागिरिशाख्यावदामसि यथा नः सर्वविज्जगयक्ष्मं सुमनासते अद्य वोचदत्ता प्रथमोदेभ्योऽभिषगे मयीयस्य सर्वान् जम्बयन् सर्वादयातु धान्यः असव्यस्ताम्रो वरुणोर्वश्यमङ्गलः
ये चैवागं रुद्राभितो दक्षश्रुता सहस्रो वैशाखं हेडयीमहे असव्यो उदत्पतिरेलग्रीवो विलोहितः उदेनं गोपालसन्नदमुदार्यः उदेनं विश्वाभूतादरिष्टोपडयात्रः अमो सुनीलप्रीवादः साक्षात् विदुषे नस्वये सुदत्पानो हन्तेभ्यो नमः ब्रह्मजधर्मरस्तवयोरात्रियोध्यां याश्रयास्वपराता भवोप अवदत्तधरसकं सहस्राक्षरेषु विशेषजल्यानाहुका शिवो न शिवना भव विद्यन्दनकपद्यनामशल्यमानवागुमुदा अनेकं नस्ये सवापुरस्य शक्तिः या ते हेतुर्मे दृष्टवासे बभूव तेतनो तयास्मान् विश्वस्वैक्षया परिपूजा नमस्ते अस्मायुधायानादधाजिष्टवे उभाभ्यामदे नमो भागुभ्यां तवदन्मने परितेदन्मनो येतिरस्मान्मिनक्त विश्वतः अतो ईश्वराय स्पन्निते हितम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमण्यवतो दिशवे नमः नमस्ते अस्तुधन्मने भावुभ्यामदे नमः या देशश्वतवासवं बभूवते तनो दिवातरभ्यायातपदयानो रुद्रमणया या ते रुद्रदिवातनोरघोरापापकासिनीं दयानस्तनवासन्तमयाग्निसन्तापिशाकसीः नागसिंहस्तेवदशस्तवे शिवाङ्गे तदाङ्गरमाहिं शेपुरुषं जगते शिवेन वचसा त्वागिरिसाक्षावदामसि यथा नः सर्वमिज्जलयक्ष्मं सुमनासते अद्योदका प्रथमोदेभ्योऽभिषके अहीकस्तधर्माञ्जम्भयन् सर्वास्यातु धान्यः असौ यस्ताम्रो अरुणोदवर्धस्समङ्गलः ये चैमागं रुद्राभितो दक्षश्रुता सहस्रो वैशाखं हेडयीमहे असव्यो उदत्पतिनीलग्रीवो विलोहितः उदेनं गोपालसन्नदसन्नुतहार्यः उदेनं विश्वाभूतादरिष्टोपडयात्रः अमो सनीलग्रीवाय साक्षाय विदुषे अथो ये सदत्पानोहं तेभ्यो नमः प्रपञ्चधन्वनस्तभयोरात्रियोध्यां याश्रयस्वपराता भगोप अवदत्तधनस्वं सहस्राक्षसेषुते क्षीरजल्यानामुका शिवो न शिवना भव वेद्यन्दनकपद्दिकांशल्यो मानवागुमुदा अनेशं नस्येषवापुरस्सु शङ्गतिः या ते हेतुर्मे दृष्टवस्ते बभूव तेतनो तयास्मान् दक्षशक्त्या परिपूजां नमस्ते अस्मायुधायानादधाजिष्टवे उभाभ्यामुदे नमो बाहुभ्यां तव धन्मने परिते धन्मनो हेतिरस्मान् मुनक्त विश्वतः अतो ईश्वराय हितम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो ऋषभे नमः नमस्ते धन्मने बाहुभ्यामुदे नमः या देशशिवतमाशिवं बभूव तेतनो शिवातरभ्यायातपदयानो रुद्रमणया या ते रुद्रशिवातनोरघोरापापकाशिनी तया नस्तर्वासन्तमयागिरिसन्तापिशाकशीः नागसिंहस्तेवशस्तवे शिवाङ्गिरित्तदाङ्गुरमाहिकं शेपुरुषं जगते शिवेन वचदात्मागिरिशाच्छावदामसि यथा नः सर्वमिज्जगयक्ष्मं सुमनासते अद्य वोचति वक्ता प्रथमो दैव्योऽभिषके अनेकस्तधर्मान् जम्भयन् सर्वास्यातु धान्यः असौ यस्ताम्रोदपुरस्समङ्गलः ये चैमागं रुद्राभितो दक्षश्रुता सहस्रो वैशाखं हेडयीमहे असव्यो उदत्पतिनीलग्रीवो विलोहितः उदैनं गोपालसन्नदसन्नुतहार्यः उदैनं विश्वाभूतादरिष्टोपडयातिनः नमोऽस्तु नीलग्रीवादः साक्षात् विदुषे अथो ये सदत्पानोहं तेभ्यो नमः प्रपञ्चधन्वनस्तोभयोरात्रियोध्यां याश्रयस्वपराता भवोप अवदत्तधनस्वं सहस्राक्षसेषुते विशेषशल्यानामुका शिवो न शिवना भव वेद्यन्दनकपद्दिकांशल्यो मानवागुमुदा अनेकं नस्ये सवापुरस्सु शक्तिः या ते हेतुर्मे दृष्टवस्ते बभूव तेतनो तयास्मान् विश्वस्वैक्षया परिपूजा नमस्ते अस्मायुधायानादधाजिष्टवे उभाभ्यामुदे नमो बाहुभ्यां तव धन्मने परिते धन्मनो हेतिरस्मान्मिनक्त विश्वतः अतो ईश्वराय स्पन्निते हितम् ॐ पृथिवी शान्ता साग्निना शान्ता सामे शान्ता सुशकं शमयतो तदन्तरिक्षकं शान्तं तद्वायुना शान्तं तन्मे शान्तकं सुशकं शमयतो द्यौः शान्ता सादित्येन शान्ता सामे शान्ता सुशकं शमयतो पृथिवी शान्ति अन्तरिक्षकं शान्ति द्यौः शान्ति दिशः शान्ति अवान्तरदिशा शान्तिः भक्तिः शान्तिः वायुः शान्तिः नक्षत्राणि शान्तिः आपः शान्तिः ओषधयः शान्तिः वनस्पतयः शान्तिः गौः शान्तिः यथा शान्तिः
अश्वशान्तिः पुरुषशान्तिः ब्रह्मशान्तिः ब्राह्मणशान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः। ॐ भानो भास्कर मार्ताण्ड खण्डरश्मि दिवाकराम् आयुरारोग्य ऐश्वर्यं श्रियं पुष्टिं च वर्धया। भानो भास्कर मार्ताण्ड खण्डरश्मि दिवाकराम् आयुरारोग्य ऐश्वर्यं श्रियं पुष्टिं च वर्धया। भानो भास्कर मार्ताण्ड खण्डरश्मि दिवाकराम् आयुरारोग्य ऐश्वर्यं श्रियं पुष्टिं च वर्धया। भानो भास्कर मार्ताण्ड खण्डरश्मि दिवाकराम् आयुरारोग्य ऐश्वर्यं श्रियं पुष्टिं च वर्धया। भानो भास्कर मार्ताण्ड खण्डरश्मि दिवाकराम् आयुरारोग्य ऐश्वर्यं श्रियं पुष्टिं च वर्धया। ॐ सर्वे जनाः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु। हरिः ॐ।